Namaste. I am reciting Navagraha Stotram. जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापज्ञं प्रणतोऽस्मि दिवाकरम्। दधिशङ्कतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुण्डरुणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलञ्जनसमावासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिमिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। पलाशुपुष्पसङ्काशं तारकग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवावया दिवारात्रौ विघ्नशान्तिर्भविष्यति। नरनारी नृपाणां च भवेद्दुःस्वप्ननाशनम्। ऐश्वर्यम् अतुलां तेषम् आरोग्यं पुष्टिवर्धनम्। ग्रहनक्षत्रजः पीडा तास्करग्निसमुद्भवः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूतेन संशयः। Thank you.